आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपं जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं
जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम्
जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयवां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम्
जयावां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावां जपं नित्यम् अक्षयं परमं शिवम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावां जपं नित्यम् अक्षयं परमं शिवम्